श्री ऋणहर्त्रे गणेश स्तोत्रम् विनियोगः। ॐ अस्य श्री ऋणहर्त्रे गणपति स्तोत्र महामन्त्रस्य सदाशिवऋषि अनुष्टुप् छन्दः श्री ऋणहर्त्रे गणपतिर्देवता ग्लौ बीजं गं शक्तिः गं कीलकं मम सकल ऋणनाशने जपे विनियोगः। करन्यासः। ॐ गणेशाङ्गुष्ठाभ्यां नमः। ॐ ऋणं छिन्दे तर्जनीभ्यां नमः। ॐ वरेण्यं मध्यमाभ्यां नमः। ॐ हुं अनामिकाभ्यां नमः। ॐ नमः कनिष्ठिकाभ्यां नमः। ॐ फट् करतलकरपृष्ठाभ्यां नमः। षडङ्गन्यासः। ॐ गणेशहृदयाय नमः। ॐ ऋणं छिन्दे शिरसे स्वाहा। ॐ वरेण्यं शिखायै वषट्। ॐ हुं कवचाय। ॐ नमः नेत्राय वौषट्। ॐ फट् अस्त्राय फट्। ध्यानं। सिन्दूरवर्णं द्विभुजं गणेशं लम्बोदरं पद्मदले निविष्टं ब्रह्मादिदेवैः परिसेव्यमानं सिद्धेयुतं तं प्रणमामि देवम्। मन्त्रः। ॐ गणेशार्णं छिन्दे वरेण्यं ॐ नमः फट्। अथ स्तोत्रम्। सृष्ट्यादौ ब्रह्मणा सम्यक् पूजिता फलसिद्धये तदैव पार्वती पुत्र ऋणनाशं करोतु मे। त्रिपुरस्य वधात् पूर्वं शम्भुना सम्यगर्जितः तदैव पार्वती पुत्र ऋणनाशं करोतु मे। हिरण्याकशिप्वादीनां पदार्थे विष्णुनार्चितः सदैव पार्वती पुत्र ऋणं नाशं करोतु मे। महिषस्य वधे देव्या गणनाथः प्रपूजितः सदैव पार्वती पुत्र ऋणनाशं करोतु मे। तारकस्य वधात् पूर्वं कुमारेण प्रपूजितः सदैव पार्वती पुत्र ऋणनाशं करोतु मे। भास्करेण गणेशो हि पूजितश्छविसिद्धये सदैव पार्वती पुत्र ऋणनाशं करोतु मे। शशिना कान्तिवृद्ध्यर्थं पूजितो गणनायकः सदैव पार्वती पुत्र ऋणनाशं करोतु मे। पालनाय स्वतपसां विश्वामित्रेण पूजितः सदैव पार्वती पुत्र ऋणनाशं करोतु मे। इदं ऋणहरस्तोत्रं तीव्रदारिद्र्यनाशनम् एकवारं पठेन्नित्यं वर्षमेकं समाहितः। दारिद्र्यादारुणान्मुक्तः कुबेर सम्पदं व्रजेत्। पठन्तोऽयं महामन्त्रः सार्धपञ्चदशाक्षरः। ॐ गणेशार्णं छिन्दे वरेण्यं ॐ नमः फट्। इमं मन्त्रं पठेदन्ते ततश्च शुचिभावनः 21 संख्याभिः सहस्रवर्तनात् सम्यक् षण्मासं प्रियतां व्रजेत। बृहस्पति समो ज्ञाने धने धनपतिर्भवेत्। अस्यैवायु संख्याभिः पुरश्चरणमीरतम्। लक्ष्मावर्तनात् सम्यक् वाञ्छितं फलमाप्नुयात्। भूतप्रेतपिशाचानां नाशनं स्मृतिमात्रतः। इति श्रीऋणहर्त्रे गणेश स्तोत्रं सम्पूर्णम्।